इपिजि पाठशालायां समेषाम् अत्र स्वागतम्। मम नाम डॉक्टर विष्णुपदमहापात्र अस्ति। श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य न्याय विभागे सहायकाचार्यरूपेण कार्यरतो अस्मि। मदीय पाठ्यग्रन्थः विद्यते न्यायसिद्धान्तमुक्तावल्याः अनुमानखण्डः। निर्धारितेषु विषयेषु अस्माभिः पूर्वम् अनुमितेः स्वरूपं परामर्शस्य सामान्य स्वरूपम् अस्माभिः पाठितः। सम्प्रति तु परामर्शस्य कारणत्वम् अस्ति न वा इति विचारयामः। तथा च पूर्वपक्षव्याप्ते स्वरूपम् अत्र उपस्थापयामः। तत्र न्यायने अनुमितौ व्याप्तिज्ञानं करणं परामर्शश्च व्यापारो भवति इति नैयायिकानां सिद्धान्तः। तत्र परामर्शस्य किं स्वरूपम् इति जिज्ञासायां न्यायसिद्धान्तमुक्तावलिकारैः विश्वनाथपञ्चानन भट्टाचार्यैः परामर्शस्य स्वरूपम् इत्थं प्रतिपादितं कारिकावल्यां। व्याप्यस्य पक्षवृत्तित्वधिः परामर्श उच्यते। अर्थात व्याप्ति विशिष्ट वैशिष्ट्यावगाही ज्ञानं परामर्शः स च परामर्शः अनुमितौ जनकं भवति। परन्तु परामर्शस्य कारणत्वम् अस्ति न वा इति विचारावसरे मीमांसकैः उच्यते परामर्शस्य कारणत्वं नास्ति। परामर्श ज्ञानम् अन्तरापि अनुमितेः दर्शनात् परामर्शस्य कारणत्वम् अस्माभिः नाङ्गीक्रियते। तथा च तत्र आदौ नैयायिकानां मते कीदृशः क्रमः, मीमांसकानां मते च कीदृशः क्रमः इति विचारयामः। तत्र नैयायिकानां नये आदौ लिङ्गदर्शनं, तदनन्तरं व्याप्तिस्मरणं, तदनन्तरं परामर्शः, तदनन्तरं च चतुर्थक्षणे अनुमितिर्भवति। मीमांसकानां मते तु आदौ धूमवान् पर्वत इति प्रत्यक्षं, तदनन्तरं च व्याप्तिस्मरणम् इति ज्ञानद्वयाद् एव तृतीयक्षणे अनुमिति भवति इति कृत्वा परामर्शस्य कारणत्वं सर्वथा न युक्तम्। एतद् एव अभिप्रायं मनसि निधाय विश्वनाथ पंचानन भट्टाचार्यैः मुक्तावल्याम् उच्यते यत्र धूमवान् पर्वत इति प्रत्यक्षं, तदनन्तरं वह्निव्याप्यो धूमः इति व्याप्तिस्मरणं, तदनन्तरम् इति ज्ञानद्वयात् एव अनुमिते दर्शनात् व्याप्ति विशिष्ट वैशिष्ट्यावगाही ज्ञानम् अनुमितौ सर्वत्र न कारणम्। तेषाम् अयम् आशयः, यदि धूमवान् पर्वत इति पक्षधर्मता ज्ञानस्य प्रत्यक्षं भवति, तदनन्तरं च यत्र यत्र धूमः तत्र तत्र वह्निः इत्याकारकं व्याप्तिस्मरणं भवति, एतादृश ज्ञानद्वयाद् एव यदि अनुमितिः सम्भवति तर्हि व्याप्ति विशिष्ट वैशिष्ट्यावगाही ज्ञानात्मकस्य परामर्शस्य कारणत्वं मास्तु। तदुपरि केचित् इत्थं प्रलपन्ति, किं ज्ञानद्वयादेव अनुमितिर्भवति उत अन्यत् किमपि कारणं स्वीक्रियते इति जिज्ञासायां पुनः मीमांसकाः प्रवदन्ति, किन्तु व्याप्यतावच्छेदक प्रकारक पक्षधर्मता ज्ञानस्य एव कारणत्वम्। तथा च न केवलं धूमवान् पर्वत इति पक्षधर्मता ज्ञानात्
वह्निव्याप्यो धूमा इति व्याप्ति स्मरणाच्च न अनुमितिर्भवति अपितु व्याप्यतावच्छेदक प्रकारक पक्षमता ज्ञानस्यापि कारणत्वं स्वीक्रियते। अर्थात व्याप्य परतो वन्यमान धूमादित्यत्र व्याप्य धूम भवति, व्याप्यता धूमे तिष्ठति, व्याप्यतावच्छेदकं धूमत्वं भवति। तर्हि धूमत्व प्रकारकं यद् ज्ञानं नाम व्याप्यतावच्छेदक प्रकारकं धूमज्ञानं, धूमज्ञानस्य धूमत्वेन धूमज्ञानस्य एव कारणत्वं स्वीक्रियते, न तु केवलं व्याप्ति स्मरणं न वा पक्षमता ज्ञानम् अपि च एतेषां त्रयाणाम् एव समुदाये सत्त्वे एव अनुमित्यात्मक कार्यस्य उत्पत्तिर्भवति इति मीमांसकानाम् अभिप्रायः। अतएव मुक्तावलिकारे उच्यते किंतु व्याप्यतावच्छेदक प्रकारक पक्षमता ज्ञानस्यैव कारणत्वम् अतः विशिष्ट वैशिष्ट्यावगायी ज्ञानं न सर्वत्र अनुमितौ कारणम्। विशिष्ट वैशिष्ट्यावगायी ज्ञानस्य कारणत्व कल्पने गौरवात्। मीमांसकैः यत् व्याप्यतावच्छेदक प्रकारक पक्षमता ज्ञानस्य कारणत्वं स्वीकृतम् एवञ्च परामर्शस्य कारणत्वम् अस्वीकृत्य जो हि लाघव पक्षः प्रदर्शितः नैयायिके उच्यते तन्न युक्तः। यतः यत्र दूरात् अयं धूमो आलोको वा इति संदेहः तत्र व्याप्यतावच्छेदक धूमत्व प्रकारक ज्ञानस्य अभावेपि वह्निव्याप्यवान् अर्थात वह्निव्याप्य धूमो वा भवतु आलोको वा भवतु परंतु तत्र धूमत्वेन धूमस्य निश्चय न जातः अपितु अयं धूम आलोको वा इति संदेहः तस्मिन्नेव स्थले वह्निव्याप्यवान् इति ज्ञानादपि अनुमिते दर्शनात् तत्र मीमांसकाभिमत व्याप्यतावच्छेदक प्रकारक पक्षमता ज्ञानस्य असत्वात् कारणाभावाच्च तत्र अनुमित्यात्मक कार्यस्य दर्शनात् भवति तत्र व्यतिरेक व्यभिचारः। नाम कारणाभावात् कार्य सत्वम् इति व्यतिरेक व्यभिचारः भवति। अतः मीमांसकानां मते तु व्यभिचार दोषस्य आपत्तिः। एवञ्च मीमांसकयुक्तं मन्मते नाम मीमांसकमते तु लाघवं व्याप्ति विशिष्ट पक्षमता ज्ञानस्य अस्वीकारे तदपि न युक्तं। यतोहि अस्माभिः तु लिंगदर्शनं व्याप्तिस्मरणं परामर्शस्य कारणत्वमिति कारणत्रैविध्यम् अस्माभिः स्वीक्रियते परन्तु भवद्भिः तत्र धूमत्वपर्यन्तम् अनुधावनं कृतम् इति भवतां मतेऽपि धूमवान् पर्वत इति प्रत्यक्षं तदनन्तरं तु व्याप्तिस्मरणं तदनन्तरं तु व्याप्यतावच्छेदक प्रकारक पक्षमता ज्ञानम् इति कारणत्रैविध्य स्वीकारात् भवति भवतां मते यादृशं त्रिविधं कारणम् अस्माकं मतेऽपि तादृशं त्रिविधं कारणमिति अस्माभिः भवद्भिश्च स्वीक्रियते इति अनयोर्मते कार्यकारण भावे समानमिति इत्यपि वक्तुं नैव युक्तम्। एतादृश कारण समानत्व स्वीकारेपि मीमांसकानां मते लाघवम् अस्ति इति वक्तुं न शक्यते। यतोहि अस्माभिः धूमपर्यन्तम् अनुधावनं कृतम्। मीमांसकैस्तु तत्र धूमत्वपर्यन्तम् अनुधावनं कृतम्। अतः धर्मीम् उपेक्ष्य धर्मस्य अपेक्षा करणात् भवति मीमांसकानां मते गौरवम्। एकदोषश्च व्यभिचार दोषः अपरश्च धूमत्वपर्यन्त अनुधावनम् इति दोषद्वय संभावनात् मीमांसकाभिमतं व्याप्यतावच्छेदक प्रकारक पक्षमता ज्ञानं तादृशज्ञानेन अनुमितिर्भवति इति कथनं नैव सर्वथा रुचिकरं भाति। अतः मीमांसकानाम् अभिमतं परामर्शस्य कारणत्वं नास्ति इति मतं नैव युक्तम्। न्यायाभिमतं परामर्शकारणतावादम् एव अवश्यम् अभ्युपगन्तव्यम्। अन्यथा यदि मीमांसकाभिमतं परामर्शकारणतावादं नाङ्गीक्रियते तर्हि
यत्र धूमवान पर्वत इति प्रत्यक्षम जातम तत्रापि धूमत्व प्रकार का धूम ज्ञान से सत्वात् कारण से विद्यमानत्वात् केवलम धूमवान पर्वत इति प्रत्यक्ष ज्ञानेनापि अनुमिति स्यात् तत्र अनुमिति न भवति परंतु भवतां मते मीमांसकानां मते तु कारणम् अस्ति इति कृत्वा कार्यस्य उत्पत्तिः जायेत तथा न संभवति इति कृत्वा केवलं धूमवान पर्वत इति ज्ञानादपि अनुमितिर्भवेत् इति आशंकायां मीमांसकाभिमतं व्याप्यतावच्छेदक प्रकार का पक्षमताति घटितं कारणतावादं नैव युक्तम्। न्यायमते तु केवलं धूमवान पर्वत इति प्रत्यक्ष ज्ञानेन अनुमितिर्न भवति अपितु धूमे यदि बन्हे व्याप्ति स्यात् धूमे च पक्षमता ज्ञानं यदि स्यात् तादृशं विशिष्ट वैशिष्ट्यावगाय ज्ञानं यत् परामर्श ज्ञानं तादृश परामर्श ज्ञानस्यैव कारणत्वम् अस्माभिः स्वीक्रियते तादृश ज्ञानाभावात् धूमवान पर्वत इति प्रत्यक्ष सद्भावे अनुमिति न भवति इति मन्मते तु व्यभिचारो नास्ति भवतां मते मीमांसकानां मते तु व्यभिचार भवति इति कृत्वा मीमांसकानां मतं नैव युक्तम्। यदि च मीमांसकै उच्यते यत्र कारणसत्त्वे कार्य भावात्मक अन्वय व्यभिचारः नाम धूमवान पर्वत इति ज्ञानसत्त्वे यत्र अनुमिति न भवति तत्र कारणस्य विद्यमानत्वे भी कार्यस्य असत्त्वदशायां यो हि अन्वय व्यभिचारः प्रदर्शितः नैयायिकैः तन्न युक्तम्। तद्वारणाय यदि गृह्यमान व्याप्यतावच्छेदक प्रकार का पक्षमता ज्ञानम गृह्यमान व्याप्ति ज्ञानम गृह्यमानान्वितौ कारणत्वं स्वीक्रियते उक्तं च मुक्तावलिकारेण न च तदानीं गृह्यमान व्याप्यतावच्छेदक प्रकार का पक्षमता ज्ञानस्य कारणत्वम् इति वाच्यं न च वाच्यम्। यदि गृह्यमान व्याप्यतावच्छेद प्रकार का पक्षमता ज्ञानस्यैव कारणत्वं स्वीक्रियते तदा धूमवान पर्वत इति प्रत्यक्षस्थले अनुमिते उत्पत्ति मा भवतु तद्वारणाय यदि अस्माभिः तत्पुरुषीयत्वनिवेशनं क्रियते नाम चैत्रस्य व्याप्ति ग्रहे मैत्रस्य पक्षमता ज्ञानात् मैत्रस्यापि अनुमितिर्भवेत् एतादृश दोष वारणाय यदि मन्मते किं भवति चैत्रस्य यदि व्याप्ति ज्ञानं भवेत् चैत्रस्य पक्षमता ज्ञानं भवेत् तर्हि चैत्रस्य एव अनुमितिर्भवति परंतु गृह्यमान व्याप्यतावच्छेद प्रकार पक्षमता ज्ञानस्य कारणत्व स्वीकारे चैत्रस्य व्याप्ति ज्ञानात् मैत्रस्य पक्षमता ज्ञानात् मैत्रे अनुमितिर् स्यात् इत्यापत्ति वारणाय मीमांसकानां मते कार्यकारण भाव कोटौ तत्पुरुषत्वस्यापि निवेशनीयतया महान गौरवं भवितुम् अर्हति। अर्थात मीमांसकानां मते महान गौरव एव कुत इति चेत् यदि चैत्रस्य व्याप्तिग्रहे मैत्रस्य पक्षमता ज्ञानात् मैत्रे अनुमित्यापत्ति वारयितुं कार्यकारणभावो तत्पुरुषीयत्वं निवेश्यते अर्थात तत्पुरुषीय व्याप्ति ज्ञानं तत्पुरुषीय पक्षमता ज्ञानं तत्पुरुषीयानुमितौ कारणम् इति यदि कार्यकारणभाव स्वीक्रियते तदा मीमांसकानां मते अनंत कार्यकारणभावापत्तिः तथा नैयायिकानां मते कीदृशः कार्यकारणभावः प्रसिद्धः इति जिज्ञासायाम् उच्यते ज्ञानं तु समवाय संबंधेन आत्मनि तिष्ठति अर्थात यत्र व्याप्ति स्मरणात्मकं ज्ञानं समवाय संबंधेन आत्मनि तिष्ठति तत्रैव समवाय संबंधेन व्याप्ति विशिष्ट पक्षमता ज्ञानस्य अपि सद्भावत्वं तत्रैव समवाय संबंधेन अनुमिति भवति इति न अस्माकं मते नैयायिकानां मते तु नानंत कार्यकारणभावः अतः विशिष्ट वैशिष्ट्यावगायी ज्ञानात्मकस्य परामर्शस्य कारणत्वम् अवश्यम् अभ्युपेयम्। उक्तं च मुक्तावलिकारेण मन्मते तु यत्र समवाय संबंधेन परामर्शः समवाय संबंधेन अनुमितिं जनयति इति मन्मते न अनंत कार्यकारण भावः यत्र च व्याप्ति ज्ञानं पक्षधर्मता ज्ञानं च स्वतंत्रम अर्थात वन्यव्याप्यवान आलकोवांश्च इत्याकारकम यत्र ज्ञानं स्वतंत्रं भवति तत्रापि कार्यकारण भाव द्वयं कल्पनीयम् तद्वारणाय नैयायिके उच्यते कार्यकारण भाव द्वय कल्पनापेक्षया तत्र एकस्य विशिष्ट कारणस्य कारणत्व स्वीकारे
फलमुखगौरवस्य दोषत्वेपि तादृशदोषः अस्माभिः नाङ्गीक्रियते। अतः उक्तं यत्र च विशिष्टज्ञानद्वयं कल्पनं तत्र विशिष्टज्ञानकल्पने फलमुखगौरवस्य अदोषत्वात्। अर्थात यदि फलप्राप्त्यर्थं किमपि कर्म क्रियते, गुरुतर कर्म कृतेपि यदि फलस्य प्राप्तिर्भवति तादृश गुरुतर कर्मणः क्लेशदायकत्वं नास्ति इति नैयायिकैः उच्यते। अतः तृतीय लिंग परामर्शस्य विशिष्ट वैशिष्ट्यावगाही ज्ञानात्मकस्य परामर्शस्य कारणत्व स्वीकारे यदि गौरवं भवति इति मीमांसकैः उच्यते, तादृशं गौरवं तु नैव सर्वथा ग्राह्यं, यतो हि फलमुख गौरवस्य अदोषत्वात् इति शास्त्रकारैः यत् प्रतिपादितं तदेव युक्तं। तद्रीत्या एव अस्माभिः विशिष्ट वैशिष्ट्यावगाही ज्ञानात्मकस्य परामर्शस्य कारणत्वं स्वीक्रियते। अतएव नैयायिकानां मते तु अनुमितो व्याप्तिज्ञानं करणं परामर्शश्च व्यापारः फलं च अनुमिति भवति इति अनुमिति कारणतावाद प्रकल्पे परामर्शस्य कारणत्वं मुक्तावलिकारैः विश्वनाथ पंचानन भट्टाचार्यैः सर्वथा तर्कमुखेन परामर्शस्य कारणतावादः संस्थापितः। अतः परामर्शकारणतावाद स्थापनानन्तरम् अस्माभिः अनुमितौ यत् करणं व्याप्तिज्ञानं भवति तद्विषयीभूता या व्याप्ति भवति तस्याः व्याप्तेः किं स्वरूपम् इति जिज्ञासायां पूर्वपक्षव्याप्तेः स्वरूपं किञ्चित् अत्र उपस्थाप्यते। तत्र तत्त्वचिन्तामणौ गङ्गेशोपाध्यायैः आदौ प्रतिज्ञातं प्रश्नमुखेन ननु अनुमिति हेतु व्याप्ति ज्ञाने का व्याप्तिः। अर्थात अनुमितौ हेतुः अनुमिति हेतुः, अनुमिति हेतुश्च तद् व्याप्ति ज्ञानम् अनुमिति हेतु व्याप्ति ज्ञानम् तस्मिन् अनुमिति हेतु व्याप्ति ज्ञाने अत्र सप्तम्यर्थः विषयत्वम्। अर्थात अनुमितौ जो हेतुः व्याप्ति ज्ञानम् तस्य व्याप्ति ज्ञानस्य विषयभूता या व्याप्ति सा का इति प्रश्नमुखेन मणिकारे यत् उपस्थापितं तस्याः पंक्तेः व्याख्यानावसरे पुनः न तावदव्यविचलितत्वम् इति मुखेन पूर्वपक्षरूपेण व्याप्ते पंचलक्षणं तैः अत्र उपस्थापितं। साध्याभावद अवृत्तित्वं, साध्यवद्भिन्न साध्याभावद अवृत्तित्वं, साध्यवत् प्रतियोगिकान्योन्याभाव असमानाधिकरण्यं, सकल साध्याभावनिष्ठाभाव प्रतियोगित्वं, साध्यवदन्या अवृत्तित्वम्। एतेषु पंचलक्षणेषु यत् पंचमं लक्षणं भवति साध्यवदन्या अवृत्तित्वम्, अन्योन्याभाव घटितम् इदं लक्षणं भवति। तस्यैव लक्षणस्य स्वरूपं प्रकारान्तरेण अत्र उपस्थापयति विश्वनाथः। व्याप्तिः साध्यवदन्यस्मिन् असंबन्धः उदाहृतः। अत्र साध्यवदन्यस्मिन् अस्मिन् इति यत् सप्तमी विभक्त्यन्तं पदं तस्य अर्थः अस्माभिः निरूपितत्वं स्वीक्रियते। असंबन्ध शब्दस्य अर्थः अत्र वृत्तित्वाभावः स्वीक्रियते। संबन्धः वृत्तित्वं, संबन्धाभाव वृत्तित्वाभावः। अर्थात साध्यवदन्य निरूपित वृत्तित्वाभाव व्याप्ति व्याप्तिलक्षणं तैः अत्र उपस्थापितम्। इदं च व्याप्तिलक्षणं स्वरूपलक्षणम्। यदि स्वरूपलक्षणं नाङ्गीक्रियते तर्हि पर्वतो वन्यमान् इति सद्धेतुस्थले धूमे लक्षणसमन्वयः भवति, व्याप्तौ न गच्छति इति पुनः धूमे अतिव्याप्ति, व्याप्तौ न गच्छति इति व्याप्तौ अव्याप्ति इत्यपि अत्र आशंका नैव कार्या। यतो हि इदं च व्याप्तिलक्षणं स्वरूपलक्षणम्। अर्थात साध्यवदन्य निरूपित वृत्तित्वाभाव संबंधेन बन्हे व्याप्यता कुत्र अस्ति, धूमे गच्छति इति कृत्वा धूमे लक्षण समन्वय भवितुम् अर्हति। अत्र इदम् अवधातव्यम्। अस्य व्याप्तिलक्षणस्य
लक्ष्यभूतः हेतु भवति सद्धेतुः। सद्धेतु नाम यत्र व्याप्तिरपि अस्ति पक्षधर्मता च अस्ति तादृश हेतुः सद्धेतुः। अतएव सद्धेतुः लक्षणं कृतं व्याप्ति विशिष्ट पक्षधर्मतावत्वं सद्धेतुत्वम्। एवंच व्याप्ति विशिष्ट पक्षधर्मता रहितो जो हेतु भवति स असद्धेतु भवति। यथा पर्वतो धूमवान् वह्नेः इत्यत्र वह्नौ पक्षधर्मता पर्वतवृत्तिता तु अस्ति एव, परन्तु धूमस्य व्याप्ति वह्नौ नास्ति इति कृत्वा पक्षधर्मता सत्त्वेपि वह्नौ धूमस्य व्याप्ते अभावात् अयं हेतुः वह्नि हेतुः नैव सद्धेतुः असद्धेतुरेव। असद्धेतु व्याप्ति लक्षणस्य अलक्ष्यभूतः, तत्र लक्षणं कदापि नैव संगमनीयं। सद्धेतौ एव व्याप्ति लक्षणं संगमनीयं। तथा च व्याप्ते लक्षणं भवति साध्य वदन्य निरूपित वृत्तित्वाभावो व्याप्ति। पर्वतो वह्निमान् धूमादित्यत्र साध्यो वह्निः वह्निमद् पर्वतादि महानसादि तदन्य जलहृदादि तन्निवृत्तिता मीनादौ वृत्तित्वाभावस्य धूमे सत्वात् धूम हेतु व्याप्ति लक्षणस्य संगतिः। पर्वतो धूमवान् वह्ने इत्यत्रापि नाति व्याप्ति, यतो हि साध्या धूमः साध्यवद् धूमवद् पर्वतादयः तदन्य तप्तय पिंडोपि भवति। तन्निरूपित वृत्तिता एव वह्नौ अस्ति इति कृत्वा वह्नौ वृत्तित्वाभावस्य सत्वात् लक्षणस्य असमन्वयात् नाति व्याप्ति। परन्तु साध्यवदन्य निरूपित वृत्तित्वाभाव इति व्याप्ति लक्षण स्वीकारे बादिभद्रं न पश्यति इति न्यायेन पुनः वह्निमान् धूमादित्यत्र व्याप्ति दातुं शक्यते। कुत इति चेत् तत्र साध्य वह्नि भवति, वह्न्यधिकरणम् अस्माभिः पर्वतादिकं गृहीतम्। यथा वह्न्यधिकरणं पर्वतादिकं भवति तथैव समवाय संबंधेन वह्न्यधिकरणं वह्न्य अवयव एव तदन्य पुनः मानसादय भवितुम् अर्हति। तन्निरूपित वृत्तिता धूमे सत्वात् वृत्तित्वस्य अभावात् धूमे लक्षण असमन्वयात् भवति अव्याप्ति। तदव्याप्ते परिहारार्थं मुक्तावलिकारे उच्यते जेन संबंधेन साध्यम तेनैव संबंधेन साध्यवान् बोध्यः। अर्थात साध्यतावच्छेदक संबंधेन अत्र साध्यवान् एव ग्राह्यः। अर्थात साध्य जेन संबंधेन स्वाधिकरणे तिष्ठति, जेन संबंधेन साध्यमत्र अभिमतं तेन संबंधेन अत्र साध्यवान् ग्राह्यः। तादृश संबंधश्च साध्यतावच्छेदक संबंधः। सामान्यतया अस्माभिः उच्यते साध्यं जेन संबंधेन तिष्ठति पर्वतादौ वा पर्वतो वह्निमान् धूमादित्यत्र वह्ने यदा अनुमिति कर्तुं वयं वाञ्छामः तदा वह्नि जेन संबंधेन अभिमतः स च संबंधः साध्यतावच्छेदक संबंधः। अत्र पर्वतो वह्निमान् धूमादित्यत्र साध्यतावच्छेदक संबंधः संयोग संबंधः। अतः संयोग संबंधेन वह्न्यधिकरणं ग्राह्यं न तो भिन्न संबंधेन। अतः संयोग संबंधेन वह्न्यधिकरणं तु पर्वतादिकमेव भवति, वन्यवय भवितुं नार्हति। यतो हि वन्यवयवस्तु समवाय संबंधेन वन्यधिकरणं न तो साध्यतावच्छेदक संयोग संबंधेन। अतः साध्यतावच्छेदक संयोग संबंधेन वन्यधिकरणं पर्वतादिकं तदन्य जलहृदः तन्निर्विवृत्तिता मीनादौ वृत्तित्वाभावस्य धूमे सत्वात् भवति लक्षण समन्वयः। अतः साध्यतावच्छेदक संबंधेन साध्याधिकरणं ग्राह्यं तथा च लक्षण स्वरूपं साध्यतावच्छेदक संबंधावच्छिन्न साध्यवदन्य निरूपित वृत्तित्वाभावो व्याप्तिः। एतादृश व्याप्ति लक्षण स्वीकारे भी पुनः आदिभद्रं न पश्यति इति न्यायेन पुनः वह्निमान् धूमादित्यत्र अव्याप्ति। कुत इति चेत् साध्यतावच्छेदक संयोग संबंधेन वह्न्यधिकरणं यथा महानसं भवितुमर्हति तर्हि साध्यतावच्छेद संबंधेन वह्न्यधिकरणम् अस्माभिः महानसं गृह्यते। तदन्य पर्वतोपि भवितुमर्हति।
तन्निर्विवृत्तिता एव धूम गच्छति इति कृत्वा भवति पुनः वन्यमान धूमादित्यत्र अव्याप्ति। अर्थात साध्यतावच्छेदक संबंधेन साध्यवदन्य निरूपविवृत्तित्वाभाव इति व्याप्ति लक्षण स्वीकारेपि वन्यमदन्य संयोगेन वन्यमद भवति पर्वतादयः तदन्य महानसादिकं तन्निर्विवृत्तिता धूमे सत्वात् भवति अव्याप्ति। तदव्याप्ते परिहारार्थम पुनः लक्षणस्य परिष्कारः अपेक्षितः। अर्थात साध्यवत् पदम यत् उपपादितं तच्च साध्यवत्वावच्छिन्न प्रतियोगिता का भेदाधिकरणं ग्राह्यं तथा च लक्षण स्वरूपम साध्यतावच्छेद संबंधावच्छिन्न साध्यवत्वावच्छिन्न प्रतियोगिता का भेदाधिकरण निरूपित वृत्तित्वाभाव व्याप्ति इत्येवं व्याप्ति लक्षणं तत्र ग्राह्यम्। उक्तं च साध्यवदन्यश्च साध्यवत्वावच्छिन्न प्रतियोगिता का भेदवान बोध्य। अर्थात अस्माभिः किं क्रियते घटाभाव इति उच्यते। तर्हि घटपदस्य अभावे यदा अन्वयः क्रियते तदा तु प्रतियोगिताकत्व संबंधेन अन्वयः भवति। अतः घटाभावः घट प्रतियोगिता का अभाव व घटत्वावच्छिन्न प्रतियोगिता का अभाव एते तु समानार्थकाः भवन्ति। तथैव अत्रापि साध्यवत् पदमपि साध्यवत्वावच्छिन्न परं ग्राह्यं नाम साध्यवत्वावच्छिन्न प्रतियोगिता का भेदवान अन्य पदस्य भेदवान इत्यर्थ स्वीकारे भेदवान इति पदार्थेन सह साध्यवत्वावच्छिन्न पदार्थस्य प्रतियोगिताकत्व संबंधेन अन्वयः क्रियते। तथा च साध्यवत्वावच्छिन्न प्रतियोगिता का भेदवान बोध्य नाम साध्यवत्वावच्छिन्न प्रतियोगिता का भेदाधिकरण निरूपित वृत्तित्वाभाव व्याप्ति इति व्याप्ति लक्षणं परिवेशितं भवति। द्रव्यं गुणकर्माण्यत्व विशिष्ट सत्वादित्यत्र सद्धेतु स्थले भवति अव्याप्ति। द्रव्यं गुणकर्माण्यत्व विशिष्ट सत्वात् अत्र पक्षः घटः घटः द्रव्यं यत्र तु बान्मान प्रत्यय न दृश्यते तत्र त्व प्रत्ययेन सह पदार्थस्य साध्यत्वं ग्राह्यं। तथा च अत्र घटः पक्षः द्रव्य पदोत्तरं बान्मान प्रत्ययो नास्ति इति कृत्वा त्व संयोजनेन द्रव्यत्वमेव अत्र साध्यं गुणकर्माण्यत्व विशिष्ट सत्ता च हेतु भवति। अत्र साध्यतावच्छेदक संबंधोपि समवायः हेतुतावच्छेद संबंधोपि समवायो भवति। गुणकर्म भिन्न सत्ता या विशिष्ट सत्ता सा च द्रव्येव तिष्ठति द्रव्यत्वमपि द्रव्ये तिष्ठति। अतः अयं हेतु नाम गुणकर्माण्यत्व विशिष्ट सत्ता रूप हेतुः सद्धेतुः। अयं हेतु च व्याप्ति लक्षणस्य लक्ष्यः। अत्रापि लक्षणं संगमनीयम्। अत्र लक्षणस्य असमन्वयात् भवति अव्याप्ति। कुत इति चेत् साध्यतावच्छेदक संबंधः समवाय संबंधः समवाय संबंधेन द्रव्यत्ववत्वावच्छिन्न प्रतियोगिता का भेदः द्रव्यत्वान् न इत्याकार का भेदः द्रव्ये ग्रहीतुं नैव शक्यते स्वस्मिन् स्वभेदा अग्रहात्। तर्हि द्रव्यत्वान् न इत्याकार का भेदः कुत्र ग्रहीतुं शक्यते गुणादौ। तत्र गुणे हेतुतावच्छेदक संबंधेन गुणकर्माण्यत्व विशिष्ट सत्ताया असत्वे भी विशिष्टं शुद्धात् नातिरिच्यते इति न्यायेन विशिष्ट सत्ता शुद्ध सत्तयोः ऐक्यात् यथा गुणादौ शुद्ध सत्ता वर्तते तथैव अनेन न्यायेन विशिष्ट सत्तापि समवाय संबंधेन वर्तते। तत्र इदम् अवधातव्यं सत्तावंत श्रेयस्ताद्या सत्ता नाम जाति सा च जाति समवाय संबंधेन द्रव्य गुणकर्मसु तिष्ठति। गुणकर्म भिन्न सत्ता तु द्रव्ये तिष्ठति परंतु विशिष्ट शुद्धा नातिरिच्यते इति न्यायेन द्रव्यत्ववदन्यस्मिन् गुणादौ विशिष्ट सत्तायापि तत्र सत्वात् लक्षण असमन्वयात् भवति अव्याप्ति। तदव्याप्ते परिहारार्थम वृत्तित्वमपि हेतुतावच्छेदकावच्छिन्न वृत्तित्वं ग्राह्यम्। अत्र हेतुः गुणकर्माण्यत्व विशिष्ट सत्ता हेतुता गुणकर्माण्यत्व विशिष्ट सत्तायां हेतुतावच्छेदकं गुणकर्माण्यत्व विशिष्ट सत्तात्वं तादृश गुणकर्माण्यत्व विशिष्ट सत्तात्वावच्छिन्नाधेयता निरूपित अधिकरणता केवलं द्रव्यनिष्ठा एव भवति। अतः
द्रव्यत्ववदन्यस्मिन् गुणादौ विशिष्टं शुद्धात्मातिरिच्यते इति न्यायेन विशिष्टसत्ताया तत्र वर्तमानत्वेऽपि या अव्याप्ति प्रसक्ता तस्याव्याप्ते परिहारार्थं वृत्तित्वं च हेतुतावच्छेदकावच्छिन्नत्वेन ग्राह्यं तथा च साध्यतावच्छेदक संबंधावच्छिन्न साध्यवत्वावच्छिन्न प्रतियोगिता भेदाधिकरण निरूपित हेतुतावच्छेद संबंधावच्छिन्न हेतुतावच्छेदकावच्छिन्न वृत्तिदात्वेतरधर्मानवच्छिन्न वृत्तिदात्वावच्छिन्न वृत्तित्वनिष्ठ प्रतियोगिता का भाव व्याप्ति इति व्याप्ति लक्षणं पर्यवसितं भवति। हेतुतावच्छेदकावच्छिन्नत्व निवेशे सति द्रव्यं विशिष्ट सत्वादित्यत्र न व्याप्ति कुत इति चेत् द्रव्यत्ववान्न इत्याकारक भेदस्य अधिकरणं गुणादिकं भवति। तत्र गुणे विशिष्टं शुद्धा नातिच्यते इति न्यायेन विशिष्टसत्ताया विद्यमानत्वेपि हेतुतावच्छेदक रूपेण नाम हेतुतावच्छेदकावच्छिन्नत्वेन या विशिष्टसत्ता भवति सा च विशिष्टसत्ता द्रव्येव तिष्ठति गुणे कदापि न तिष्ठति इति कृत्वा गुणे वृत्तित्वाभावस्य विद्यमानत्वात् भवति लक्षणसमन्वय। अतः विशिष्टसत्वात् इदं द्रव्यं गुणकर्मण्यत्व विशिष्टत्वात् इत्यत्र नाव्याप्ति। अतः अत्र व्याप्ते परिहारार्थं हेतुतावच्छेदकरूपेण वृत्तित्वमपि अत्र विवक्षणीयम् इति मुक्तावलिकाराणाम् आशयः। तथा च लक्षणव्याप्तेः पूर्वपक्षव्याप्तेः लक्षणस्य स्वरूपम् इदं भवति साध्यतावच्छेदक संबंधावच्छिन्न साध्यवत्वावच्छिन्न प्रतियोगिताक भेदाधिकरण निरूपित हेतुतावच्छेदक संबंधावच्छिन्न हेतुतावच्छेदकावच्छिन्न वृत्तितात्वेतरधर्मानवच्छिन्न वृत्तित्वनिष्ठ प्रतियोगिता का भाव व्याप्ति इति पूर्वपक्ष व्याप्तेः इदं फलितं लक्षणम् अत्र विश्वनाथ पंचानन भट्टाचार्यैः प्रतिपादितम्। एतेन अस्माभिः ज्ञातं समवाय संबंधेन वन्यधिकरणं वन्यवयमादाय अव्याप्ते परिहारार्थं वन्यमान धूमादित्यत्र साध्यतावच्छेद संबंधेन साध्यवत्वं ग्राह्यं नाम साध्याधिकरणं साध्यतावच्छेद संबंधेन ग्राह्यं वन्यमदन्य महानसादिकं स्वीकृत्य तत्र पुनः अव्याप्ते परिहारार्थं साध्यवदन्यस्य परिष्कारः कर्तव्य। तथा च तथैव मुक्तावलिकारे कृतं साध्यवत्वावच्छिन्न प्रतियोगिता का भेदवान साध्यवदन्य वृत्तित्वं ग्राह्यम् इति तैः उक्तम्। एवञ्च संयोग संबंधेन वन्यमदन्य धूमावयवे समवायिन धूमस्य तत्र विद्यमानत्वात् तत्र पुनः वन्यमान धूमादित्यत्र अव्याप्ते परिहारार्थं वृत्तित्वं हेतुतावच्छेद संबंधेन ग्राह्यं। तथा सति संयोग संबंधेन धूमावयवे धूमस्य अविद्यमानत्वात् नाव्याप्ति। एवञ्च वृत्तित्वाभावोऽपि वृत्तित्व सामान्याभाव पदेन ग्राह्यः पदार्थरूपेण स्वीकार्यः। नो चेत् तत्र धूमवान् वन्य इत्यत्र धूमवदन्य जलहदे वन्यात्मक हेतोः अभावात् पुनः तत्र अतिव्याप्ति तदतिव्याप्ते परिहारार्थं वृत्तित्वाभावश्च वृत्तित्व सामान्याभाव पदार्थरूपेण विचारितः। एवञ्च द्रव्यं विशिष्ट सत्वात् इत्यत्र अव्याप्ते परिहारार्थं वृत्तित्वं हेतुतावच्छेदक अवच्छिन्न रूपेण ग्राह्यम् इत्यपि तैः प्रतिपादितं। तथा च संपूर्ण रूपेण पूर्वपक्ष व्याप्तेः फलितं लक्षणं भवति साध्यतावच्छेदक संबंधावच्छिन्न साध्यवत्वावच्छिन्न प्रतियोगिता का भेदाधिकरण निरूपित हेतुतावच्छेदक संबंधावच्छिन्न हेतुतावच्छेदकावच्छिन्न वृत्तितात्वेतरधर्मानवच्छिन्न वृत्तित्वनिष्ठ प्रतियोगिता का भावो इति व्याप्ते लक्षणं फलितं भवति। एवञ्च एतेन अस्माभिः ज्ञातं न्यायनये परामर्शस्य कारणत्वमस्ति। परामर्शस्य कारणता अनङ्गीकारे व्यभिचारोऽपि आगच्छति। कुत्रचित् च अन्यव्यभिचारः कुत्रचित् च व्यतिरेकव्यभिचारः। तादृशव्यभिचारवारणाय परामर्शस्यापि नाम विशिष्टवैशिष्ट्यावगाहि ज्ञानस्य परामर्शस्य अनुमितौ कारणत्वम् अवश्यं स्वीकार्यं। तादृशकारणतावादः समवायसम्बन्धेन ग्राह्यः न तु तत्पुरुषीयत्वनिवेशेन कार्यकारणभावः स्वीकार्यः।
जतो हि तत्पुरुषीयत्वस्य आनन्त्यात् अनंत कार्यकारणभावापत्ति स्यात्। अतः समवाय संबंधेन कार्यकारणभाव स्वीकार्य एवंच अनुमितौ यत् करणं व्याप्तिज्ञानं तद्विषयीभूता या व्याप्ति तस्याः व्याप्तेः किं स्वरूपं तस्य स्वरूप निर्वचनावसरे साध्यवदन्यस्मिन् असंबंध उदाहृतः इति कारिकया व्याप्ते स्वरूपं तै उद्भावितं तस्य मुक्तावल्यां जो ही परिष्कारः आचार्यैः पंचाननभट्टाचार्यैः कृतः तस्य स्वरूपस्य अत्र विश्लेषणम् अस्माभिः कृतम्। एतेन पूर्वपक्ष व्याप्तेः स्वरूपम् अत्र दिग्दर्शनरूपेण अस्माभिः अत्र चर्चितम् उपस्थापितम्। अग्रे च पूर्वपक्ष व्याप्तेः कथं परिहारः कथं च सिद्धान्तलक्षणस्य उद्भावनं भवितुम् अर्हति तस्य उपस्थापनम् अग्रे करिष्यते। अत्रैव पूर्वपक्ष व्याप्तेः स्वरूपम् उपस्थाप्य सर्वेभ्यः प्रणवाञ्जलिं समर्प्य अत्रैव उपरमामि। धन्यवादः।